इच्छामि एकमासं न वन्देयं वदामि। इच्छाकारेण सन्धिः भगवन् इर्याभयं परिक्रमामि इच्छामि परिक्रम्यम् इर्याभय्य विरहणाय गमनागमने पाणकमने व्यकमने हर्यकमने ओसा उत्तिंग पणगदगमति मकड़ संतान संकमने जे मे हिवा विराह्य एगेन्द्य वेन्द्य तेन्द्य चौरेन्द्य पंचेन्द्य अभिहयवत्य लेसिय संगहिय संगतिय पर्याव्य किलामिया उद्व्य ठानव ठाणं संकमिया जीव्यावव्रव्यत समिच्छामि दुक्कडम तस उत्तरीकरणं पायचित्करणं मिश्रीकरणं मिश्रीकरणं पावाणं कमानं निकायेन ठैठामि कौसर्गम् अनंत उसस्यनं निसस्यनं खास्यनं क्षीणं संभायेन मुद्रणं निसर्गणं भमर्ये पितुमुषाय सुमे मंगल संचालयं सुमे खेल संचालयं सुमे नृत्य संचालयं एवं ये हिमागा हिम भोग विरयोज में कौसर्ग जाव अरिहंतानं भगवंतानं नमःकरणं न परिमे तावकयं ठाननं मौननं झारणं એક લોગસ નહીં આવે તો ચાર નવકાર કૌસર્ગ અપાનું બોસી. નમો પર્યંતાણમ. लोगस्सौजो अग्रे धम्मतिथय रजने अर्यन्ते तेषां चौविसां पिके सर्वमध्यं च वन्दे सम्भवम् अभिनन्दनं च सुमें च पमपं सुपासं जयं च चन्दपं वन्दे सुवें च पुष्पदन्तं तेलसिजं च वासुपूज्यं च विमलमनन्तं च अरिन्दमं सन्तिं च वदामि कुन्तुमरं च मल्यं वन्दे मनसुभ्यं नमे जिणं च वदामि रिक्तनिमि पासं तवद्बाणं च एवं वित्वा विहिरमलपेन जन्मना च विसन्ति जनरतित्यरामे पश्यन्तु कृत्येव निमया जे इल्लोक सत्तमा सिद्ध आरोग्य बहिला समाय वरमत्तमं निंतु चन्ने सनिमलैरा ऐक्यैकैरा सागर वर गंभीरा सिद्धा सिद्धि मम दिसन्तु। ઇચ્છામિ ખમાસમનો વંદેહું જામી જાય નિશિયાય નખેન વદામિ. ઇચ્છામિ ખમાસમનો વંદેહું જામી જાય નિશિયાય નખેન વદામિ. ઇચ્છામિ ખમાસમનો વંદેહું જામી જાય નિશિયાય નખેન વદામિ. ઈચ્છા કારણે સંદેશા ભગવાન અરિહંત પદ રેખા કરુજે ઈચ્છા. श्री अरिहंत अनंत नाम दर्शन अनुरागी लोकालोक प्रकाश रूप आतंगुण रागी मन पर्याय शुद्ध रूप प्रकट भेद विलासी भासक निज द्रव्य स्वभाव गुण पर्याय के भासी अंत समय क्षय कर्म करी ए पाय शिव पदवास निधि उदय चरित गणी वंदे जिन परतास। जम किंचिनाम तिथम सर्गे पायली मानुषे लोय जायन जिन विमाई ताई समवाय वंदामि नमोत्थुणम अरिहंतानं भगवंतानं ऐगरानं तथ्यराणं सेम समुदानं पुरुषोत्तमानं तुलसस्यानं पुरुष पुनर्यानं स्वर्गलक्ष्यं लोकोत्तमानं लोकनानं लोक्यानं लोकविभानं लोकपचोग्रानं अभयजयानं चित्कुजानं मगजयानं शरणजानं भूजानं समजानं धम्मदिशानं धम्मनायकानं धम्मसाजनं धम्मवरचौरन्त्य चक्रवर्तिणम अपडिहवर्णानं संदानं वेटचमानं जिनानं जाव्यानं तिन्नानं कार्यानं बुद्धानं भूयानं पितानं मोग्रानं संवृणं संदर्शनं श्रीमन्मर्वमन्तमखैमवमपिण्ड्रावति सिद्धिगीनामदेवं ठाणं संपट्टानं नमो दिनानं दिव्यानं जय अय्य सिद्ध जय भक्तन्ति नाट्यकाले संप्रिय वर्तमानं समृद्धि विहेन वन्दामि। जावतिषि पुण्य अय्य तिर्यदय सभायं तै वन्दे ये सत्व तत्त संताय जावन्त केवि सहु भर हे रवे मा विदेश विकृते सिं पणत विहेन दंड वीर्याणं नमो अरत सिद्धाचार्योपाध्याय सर्वसाधुभ्य। श्री अरिहंत अनंत स्वरूपी वंदत बहु सुख पाया सर्व विभावन संगत जीने निज भावे लय लाया धर्मादिक षड द्रव्य प्रकाश भाषक गुण पर जाया नित्यादिक इम पक्ष करीन बहुविध भेद दिखाया अन्य निवर्तक निज पद भाषक हो अन्य निवर्तक निज पद भाषक वीत राग गुण भाया निधि उदय गण चारित्र नंदी अरिहंत रूप बताया श्री अरिहंत अनंत स्वरूपी श्री अरिहंत अनंत स्वरूपी बंदत बहु सुख पाया सर्व विभावन संगत जीने निज भावे लय लाया। मस्तक की अंजलि। जय वीरा जगगुरु हो मम अपभाव भय भव निव्य मकानुसारी ऐट फल सिद्धि लोक विरुद्ध चाहो गुरु शनी परत करणं च सुह गुरु जगत सेना अभाव खंडा अरिहंत चर्याणं करीम कौसगम वंदनवते पूर्वते सकारवते समानवते भुला भवते निर्वसवते सदाय न्याय ध्येय मैनु पेवर मैने ठामि कौसगम अनंत सस्यनं निसस्यनं खास्यनं चेयनं जमयनं उद्वेणं अन्य सगणं ममले पित्तमचय सुमे मंग संचालिं सुमें खेल संचालिं सुमें विधि संचालिं मे मयि मागारि मको गोपिरयो उज्जमे कौसग जावरियंतानं भगवंतानं नमो करणं न परिमिता भुकयं चरणं मननं चरणं। एक नौकार का कौसक थुई सुन के पाल जो अपाणम वो सिरामी। नमो अरत सिद्धाचार्योपाध्याय सर्वसाधुभ्य। सुरनर विनंदित अभिवंदित त्रिभुवन ईश प्रातिहार अतिशय शोभे जसु चौतीश पंचदीश गुणे करिवाणी जसु गंभीर श्री अरिहंत नमिये कर्म निकंदन वीर। नमो अरिहंताणं इच्छामि खमासमो वंदे ओम जामिजाय निसिंहाय मते नमः। इच्छामि खमासमो वंदे ओम जामिजाय निसिंहाय मते नमः। इच्छामि खमासमो वंदे ओम जामिजाय निसिंहाय मते नमः। इच्छा कारण संदिशा भगवान सिद्ध पद भेटवा चैत्य वंदन करूजी एक। हस्वाक्षर प्रमाण काल 14 घंटाणे वस्कर की नोय योग रोज शैलेशी ध्याने पर परिणति अनुराग त्याग शुद्धात्म संगी न परदेश श्रेणी निष्ठा शिवरंगी ज्ञात ज्ञाय चित्त ज्योति स्वरूपी निधि उदय चारित नंदी प्रणवे निज रूपी। जम किंचिनाम सगे पायली मानुसी लय जाय जिन टाइम समय वंदामि। नमो थुणमर्यंतां भगवंतां मैत्रां तीर्थिराणं संयम संबुदां पुरुषोत्तमानं पुरुषस्यानं पुंसपुण्डर्यां पुरुषरगन्धत्यां लोकोत्तमानं लोकज्ञानं लोक्यानं लोकविवानं लोकजोगवानं अभयदानं चकुटानं मगदानं सरंजानं गोविदानं धमजानं धमदेशानं धमनायकानं धमसारणं धर्मवरचौरं चक्रवर्तिनं अपरिहयवनानं संधारणं पेटचमानं जिनानं जाभयानं तिनानं तार्यानं बुद्धानं भूयानं तानं औग्राणं सन्मानं सदर्शनं श्रीमन्नर्वमर्थ मखैम पुनरावृत्ति सिद्धि के नाम जयधारं संप्रचारणं नमो चिनां जिबेनं जय सिद्ध जय भव संति नागि काले संपय वर्तमानं संविति विहेण वंदामि। जावंति श्री मुदय अयति लय स्वयं ते वंदे ये संतो तत्व संताई जावंत के विसौ भरे रवे माविदय सव्वे सिंते सिं पणत्वेन दंड वीर्याणं। नमो अरत सिद्धाचार्य पदय सर्वसाधुभ्य। शुद्ध स्वरूपी आत्मरूपी सेवो निज परिणति चिदरूपी सहजानंदी आत्मविलासी सर्वसमे चौनंत अभ्यासी अव्यक्ति शक्ति सहज प्रवर्ती सर्व विभावनो संगनिवर्ती सर्व विभावनो संगनिवर्ती सादि अनादि अनंत रूपी अव्याबाध वगाह स्वरूपी ज्ञायक ग्राहक व्यापक भोगी परमानंदी तन्मय योगी निधि उदय कर चालित नंदी तादात्मताय त्रिकरण बंदी तादात्मताय त्रिकरण बंदी शुद्ध स्वरूपी आत्मरूपी सेवो निज परिणति चिद रूपी। मस्तक की अंजलि। जय विराज गुरु ममतोपभावो भैवमग्न्यव्यमगानुसारी फल सिद्धि लोक विरुद्ध चाव गुरुजन परत करणं च सु गुरु जगोतव्यं सेवना भावमखंडा अरिहंत सिद्ध पद आयद्वा करीम संसर्गम वंदनवते तुलवते स्कारवते समानते गुहिला भक्ते निरुवसगवते सदाम्य धने अनुपेह वर्धमाने ठामि कंसगम अनंत सस्यनं निसस्यनं खास्यनं क्षीणं जमयनं उद्वेणं वाणी सज्जनं ममली पितृं च सुमे मग संचालित सुमं के संचालित सुमं नित्य संचालित में मयि मागार मभोगविरयो सुमे कौसगो जाप अरिंतान भगवंतान नमो करणं न प्रेमी तावकायं ठानेनं मनेनं चानेनं एक नकार का कौसक स्तुति सुनके पाज अपाणं बसिरामे। नमो अरत सिद्धाचार्य पदय सर्वसाधुभ्य। परसंगत जीने लीन भयो निज संग जस रूप अरूपी आत्म सत्ता रंग। एक सिद्ध गाहे सिद्ध अनंत समाय भक्ति वर प्रण सिद्ध सकल गुणदाय। नमो अरिहंताणं इच्छामि खमासमो वन्दे ओं जामिजाय निश्रियाय मथये वदामि। इच्छामि खमासमो वन्दे ओं जामिजाय निश्रियाय मथये वदामि। इच्छामि खमासमो वन्दे ओं जामिजाय निश्रियाय मथये वदामि। इच्छा कारण संदेशा भगवान आचार्य पद चैत्यवंदन करूची इच्छा। जैन आगम सुप्रकाश भान भविजन मनमोहन षड्गुण धार चारित पद सोहन तप संयम कर सूरवीर रिपु कर्म विनंदन संवर भाव सुवासनी तिगण मंडन पंचाचार शुभीन लीन अप्रमत्त गुणतानक निधि उदय चारित गणी नमत श्री गुणदायक। नमोत्थुनम अरिहंताणं भगवंताणं ऐकदानं तिथेराणं सेन शब्दानं पुरुषोत्तमानं पुरुषस्यानं पुरुषपुंडर्यानं पुरुषस्वर्गदतिनं लघुत्तमानं लोकनानं लोक्यानं भक्तिपानं भक्तचक्राणं अभयदानं चकुदानं मगदानं शरणदानं बोहिदानं धम्मदानं संदेशानं धम्मनायदानं धम्मकारिणं धम्मवच्चरं चकवटिनं अपरिहाय वर्णानं संधारणं द्वैतसुमानं जिनानं दव्यानं तिनानं तार्यानं बुद्धानं बोह्यानं तानं मोग्राणं समरणं शब्दश्रम शिवमय मर्ममंत मखं मभम पुनरावृत्ति सिद्धिं नादं प्राणं संपटाणं नमो चिनानं जीवनं जय सिद्धा जय संति नागे काले संपई वटमानं संवेति ध्यान वंदामि। जागृति से मोठ्या अयति रेले स्वायंते मंदे ये संतो तत्त संताई जागृत के भी सब भरे रवे मामदे सब सिद्धे पणोत्वेन्ति दंड वेरियाणं। नमो अरत सिद्धाचार्य पद्याय सर्व साधुभ्य। आचार्य गुण धामी एतो धर्म धुरंधर रामी हो भविजन सेवजो। पंचाचार सुरागी एतो निज गुण पाही पागी हो भविजन सेवजो। जनागम सुप्रकाशी मत स्याद वाद सुविलासी हो भविजन सेवजो। शासनव खूब बिलोई नव तत्व रतन सहु होई हो भविजन सेवजो। साधक सत्ता सुविलासी शुभ धर्म ध्यान अभ्यासी हो भविजन सेवजो। निधि चारित सुहाई एतो अविचल पद सुखदाई हो भविजन सेवजो। आचार्य गुण धामी एतो धर्म धुरंधर रामी हो भविजन सेवजो। जय विराजक गुरु हो मम त्वपभावो भैवं भवदेव गाणसार्य परिस्थिति लोक विरुद्ध चाव गुरुजन त्वपरत करणं च सगुरु जगत घंटे नाभव मखंडा आचार्य पद आराधवा करिणी तो सगम अनंत सचरण सचरण खासियम चिरम संबाई नमुरेण माजगण ममलित तुमचाय तुम्ही मंगल संचालन स्मरण संचालन स्मरण संचालन एमा यही मागारी मगोगबरी युद्ध कौसगो जावदीयतान भगवंतान नमकारण न परिमिता उटैन ध्यानन मोनन जानन एक नौकार का कौसर थ्री सुन के पास जो अपानम वसीरामी। नमो हरियंताणं नमो रत सिद्धाचार्य पद्याय सर्वसाधुभ्य। आचार्य नमिये तीजे गुण गणधार गच्छ भार धुरंधर पंचाचार विचार अप्रमत्त गुण ठाने चिदानंद रस स्वाद जिन श्रुतानुसारे भाषे श्री सत्पाद। नमो हरियंताणं इच्छामि खमासनो वन्दे ओं जामिजाय निश्रियाय इच्छामि खमासमनो वन्दे ओं जामिजाय निश्रियाय मथये वन्दामि। इच्छामि खमासमनो वन्दे ओं जामिजाय निश्रियाय मथये वन्दामि। इच्छा कालेण संदिशा भगवत उपाध्याय पद भेटवा चैत्यवंदन करोजी इच्छा। पाठक गुण बविलाय ध्याय मन मंदिर माहे जिनवदेशित योग भाषु जल्दी आगाहे उपसामी पे आदिनान गुण आयते पामे निजुते अत भाषि पल्लव्यामे मदन कृत गुण जास भाष षट गांधावानर। वन्दे पाठक भावनिधि उदय गणचारित्र निर्मल। नमोत्थुणम् अरिहन्ताणं भगवन्ताणं महायुराणं तितिराणं सेन समुदायं पुरुषोत्माणं पुरुषस्यान् पुरुषपुण्डव्यान् पुरुषगन्धतिनं लघुतमां लघुनां लघ्यां लघुवां लघुचक्राणं अवैद्यां च कुदानं अगुदानं शरण्यानं वैद्यानं धम्मद्यानं धम्मदिशानं धम्मनायगणं धम्मसारिणं धम्मवर्चरन्त च कोटिनं अपडिहवनानं सन्दाराणं घटसमानं जिनानं द्रव्यं तिनानं तर्याणं बुद्धानं पुण्यानं मुक्तानं उग्राणं समृणं सदर्शनं शेमय मर्ममणतमखयं ववम पुनरावृत्ति सिद्धिगीनां देवठाणं संपटानं नमोजिनां चिदानं जय सिद्धाजिलोकन्ति नागे काले संपयवत्मानं सभ्यति वेहन वन्दामि जावन्ति चेयमुदय अयतिरेले स्वयं वन्दे ईसन्तोत्त संताय जावन्त कवि सब बरे रवे महाविद्य सभी सिद्ध प्रणोति विहेण सिद्धंत वीर्याणं नमो अरक सिद्धाचार्य पद्याय सर्वसाधुभ्यो। हम तुम्हारी बलिहारी हो ज्ञान दिनंदा, हो ज्ञान दिनंदा। मार्दव भजे मदगिरि भजे समर्षि क्रोध निवार्य। माया तरवलिया जब छेदी इच्छा जलधि उवार्यो। दुर्धर मोह महारि पुछेद दंड वैराग्य उपार्यो। हम तुम्हारी बलिहारी हो ज्ञान दिनंदा, हो ज्ञान दिनंदा। द्वेष नागवश करवा काजे उपशम अंकुश मार्यो। प्रवचन आदि संयम सेरी नाग कुटिलता वार्यो। द्वादश अंग सिझाय करीने शासन शोभा वधार्यो। निधि उदय गणिचारित नंदी पाठक पद चितरार्यो। हो ज्ञान दिनंदा, हम तुम्हारी बलिहारी हो ज्ञान दिनंदा, हो ज्ञान दिनंदा। मस्तके अंजलि। जय विराज गुरु हो ममत्व भय फल सिद्धि लोक विरुद्ध चाउ गुरु जन को प्रत कलम से सुकर जगत अव्यन से ना भव मकंदा। उपाध्याय पद आराधवा करिनी कौसगम अनकुसत्यं सत्यं खासेनं चेनं जमायिनं मुद्रणं सत्यं ममने पितुं शाय सुमे मंग संचालिं सुमे किल संचालिं सुमे जित संचालिं एमय यहि मागारि मगुगवियो तुझमे कौसगो जावरिं तान भगवंतानं नमकरणं न करेमि तावकायं ठाननं मननं ध्याननं एक नकार का कौसक थी सुके पाजो अपाणं गोसिरामि। नमो हरिहंताणं नमो रतसिद्धाचार्य पद्याय सर्वसाधुभ्यो। पाठक पद नमिये आचार्य पदयोग त्रिविधेशुत भाषे देय रत्नोपयोग। सुरगिरि समधीरा सागर समगंभीर ईश्वर संवर अर्थ सूत्र नो सीरा। नमो हरिहंताणं इच्छामि खमासमनो वंदेउं जामिजाय निशियाय मथेन नमामि। इच्छामि खमासमनो वंदेउं जामिजाय निशियाय मथेन नमामि। इच्छामि खमासमनो वंदेउं जामिजाय निशियाय मथेन नमामि। इच्छा कारण संदेशा भगवान साधु पद भेटवा चैत्यवंदन करूची इच्छा। दिग्गिरि संयम पाल वायुग संवर भावे प्रवचन सन्नांढा निज रूप रमावे। मित्रादिक चौदिठ रूप निज वृत्ति विचारे सम्यक दर्शन भाव माही स्थैर्यादि संभारे। मन वश कारण द्वितीयोग सगुण विरामे निधि हरित गणी साधु भक्ति सिरनामे। नमोत्थणं अरिहंताणं भगवंताणं माहिग्रहणं तितिराणं सेम समुदानं पुरुषोत्तमानं पुरुषस्यानं पुरुषपुण्डर्यानं पुरुषगतत्यानं लघुत्वानं लघुज्ञानं लघुज्ञानं लघुविवानं लघुपजोग्राणं अभिधानं चक्षुदानं अभिधानं शरण्यानं वैदानं संध्यानं दमन्तिशानं गमनायनं संसारणं नमवर्षणं तचक्वचिनं अपडिय वनानं संधारणं ग्रंथस्मानं जिनानं जव्यं तिनां तर्याणं बुधानं भूयानं तानं मुक्राणं समनं सदर्शनं विमलं गोमत मख्यं मगम अपंडरावती सिद्धिनां दंकां संपटाणं नमोजिनां जीवन जय सिद्धाचे वसंती नामे कार्य संपिवटमानं सविति विहेन वंदामि। जावंतीची याय मोढे तिरेले स्वयं तमिंदे संतवत संताय जावंत के विसाव भरे रवे महाविदे सवे संते सिंपाणं तुवे सिद्धांत विज्ञानं नमो अरत सिद्धाचार्य पद्याय सर्व साधुभ्य। समता सागर मुनि पद ध्याऊं शिवरामा वरचेत रमाऊं। संयम ध्याने गुप्ति सुगुता। नित्य कषाय विमुक्ता। इंद्रिय पंच प्रमादने जीता काय बंधु नग भय धीरिता। मद्वसु खंडन अव्रतवारक धर्मयति तपरिमादारक। अठारे सहस शिलांग्रथ धोरी कर्म भूमि विचरे नवकोड़ी। निधि उदय चारित्र नंदी वंदे साधु सकल गुण पूर्ण चंदे। समता सागर मुनि पद ध्यान शिव रमावर चित रमा। मस्तके अंजलि। जय भेरा जग गुरु ममत्व प्रभाव भैवम विवेम गानुसारी टपल सिद्धि लोक विरुद्ध चाउ गुरुजन को परत करणम च सुगुरु जगो तव्यण सेवना भवम खंडा साधु पद आराधवा करिमि कौसकम अन्यथ उसस्यनम निसस्यनम खास्यनम छेनम जमायनम उड्वेन मनसगणम ममलेपितम च सुमंगल संचालन सुमंगल संचालन सुमंदित संचाले में यही मागारि मगो कबिरयुज में कौसगो जावर्यंतान भगवंतान करणम न प्रेमी तावकायम ठानेणम मौनेणम छानेणम एक नौकार का कौसक त्रिसुन के पालज अपाणम मूर्ति रामी। नमो अर्यंताणं नमो रथ सिद्धाचार्य पद्याय सर्वसाधुभ्य। पंचम पद नमिये शिव साधन अनुकूल आश्रव प्रतिरोधन संवर गुणमूल। प्रमत प्रमत्ते वर्ते वारंवार कसौ कर्म खपावे श्रुतधरम व्यवहार। नमो अर्यंताणं इच्छामि खमासमनो वंदियं जामिजय निशियाय मथेय वंदामि। इच्छामि खमासमनो वंदियं जामिजय निशियाय मथेय वंदामि। इच्छामि खमासमनो वंदियं जामिजय निशियाय मथेय वंदामि। इच्छा कारिणा संदिसा भगवान दर्शन पद भेटवा चैत्यवंदन करूची क्षम। जैनागम रुचि रूप शुद्ध आतंगन भाषण कारक दीपक भाव रुचि तिहु भेद प्रकाशन। इच्छा रागी नेम लिंग पर इहा टाले धर्म निपुणता भक्ति राग दृढ़ से नति पाले। संवेगी शांति भाव ए दया वेद वखान निधि उदय चारित हिये है यह संकित गुंठान। जम किंचिनाम तम सगे पायली मानसे लोई जान जिन विमान टाइम समान वंदामि। नमोत्थुणम वलिहंताणं भगवंताणं मायग्राणं तिथिराणं सेयं सबुधाणं पुरुषोत्तमाणं पुरुषस्याणं पुरुषपुंडरीयाणं पुरुषप्रसन्नत्यां लघुत्मानं लघुज्ञानं लघुज्ञानं लोकैवानं लोकजुग्राणं अभयदानं चकुदानं मगदानं शरणं ज्ञानं बोहिद्यानं धम्मद्यानं धम्मदिश्यानं धम्मनायज्ञानं धम्मसाधनं धम्मवर्चग्रन्थचक्वटीणं अपडिहैवर्णानुसन्धारणं ब्रिटिशमानं जिनानं जाव्यानं तिनानं तार्याणं बुद्धानं बोह्यानं उक्तानं मोग्राणं सगुणं सदृशनं श्रीमन्मर्ममन्तमख्यमभमपण्ड्रवतिसिद्धिनां सर्पण्टाणं नमो जिनानं जिव्यानं चेयसिद्धा जगवसन्ति नागरिकानि संप्रेमटमानं सभ्यतिविहेन वन्दामि। जावन्ति जे मुढ्या अयति रेलसवैन्ते मन्दे युसन्तु तसन्ते जावन्त गेवि साहु बरहेरवे मा उदेशविसन्ते किं पणत्वेन सिद्धं। नमो रथ सिद्धाचार्योपाध्याय सर्वसाधुभ्य। सम्यक दर्शन हे पाय दृढ़तर घंटी भेद करायो। उत्कृष्ट भावे हे पाय जाजिरो जासटी जलधि रहायो। सड़सटी भेदे हे चाय निर्मल साधक सत्ता कहायो। त्रिकलिंगी शुद्धि हे पाय श्रद्धा चौपन गुण दिखलायो। चौपन गुण दिखलायो रे भविका चौपन गुण दिखलायो। दुर्धर दूषण हे वायुभूषण यतनाथान शतधार्यो। भाव अगारे हे संभार्यो प्रभाव कवे अवचसायो। दर्शन पद थी हे पायो शुत राणी पिन सफल दिखायो। निधि उदय थी पाव्यो चारित नंदी दर्शन भाव्यो। सम्यक। मस्तके अंजलि। जय वीर जगगुरु हो मम तो बबाऊ मगानुसारी फल सिद्धि लोक विरुद्ध चाव गुरुजन को प्रतकरणम च सुह गुरु जगत अभियन सेवना भव मखंडा दर्शन पद आराधवा करिमी कौसगम वंदन होते पण होते सकार होते समान त्या भैला भगवते निरवसगवते सदा मी आई दीर्घा नाही पेवड मनी टांग कौसगम अनंत सचन सचन खासी अंशिरं जमाई मुदिन मासगम मंगली तुमच्या सुमे मंगल संचालिम सुमे संचालिम सुमे संचालिम एमा यही मागारी मपुकग्री में कौसगम जावयंतान भगवंतान करण मतरेन तावकेम थाने मनेन छानेन एक नोटा कपसत फिसुन के कालचर पानम बोसी रामी। नमो अरिहंताणं नमो अरत सिद्धाचार्य उपाध्याय सर्वसाधुभ्य। त्रिकरण करीने पामे दर्शन योग इगत त्रिक चौपण दशविध भेदन भोग भविवांछित पूरण शिव लक्ष्मी सुरकल्प परिणति कारण सेवो साधनल्प। नमो अरिहंताणं इच्छामि खमासमनो वंदियुं जामि जाय निशियाय मथेनं नामि। इच्छामि खमासमनो वंदियुं जामि जाय निशियाय मथेनं नामि। इच्छामि खमासमनो वंदियुं जामि जाय निशियाय मथेनं नामि। इच्छा कालेन संदेशा भगवान ज्ञान पद भेटवा चैत्य अनन करुजी इक्षम। लोकालोक प्रकाश रूप निपरिणति भासे कालनादि निबुलमिते शुद्ध ज्ञान अभ्यासे चेतन पुद्गल द्रव्य भेद गुण पर्याभाषे सूक्ष्म नभ परदेश श्रेणी गुणादि प्रकाशे वर्णना गुरु लघु काल अनंत निज रूप पिछाने वंदे श्री श्रुत ज्ञान दि चारित निज ध्याने। जम किंचिनांतितं सगे पायली मानसे लय जांजी विमानतां समय मनामी। नमो तुळावरियंतां भगवंतां गिराण पितराण सेम संदान पुरुषोत्तमान पुरुष श्याम पुरुष पंड ज्ञान पुरुष स्वर्गनत्याण लघुतमान लग्नान लोक मूर्तिमान लोक जप्राण मभदान चकुदान मगदान शरणदान भैतान धम्मध्यान धम्मदिशान धम्मनाज्ञान धम्मसारेण धम्मवचन चक्वचिणम अपरिजय वनान संदारण वेटसमान चिनानं जापयानं किन्नानं ताजानं बुद्धानं भूयानं तानं मुग्राणं समनं सदर्शनं श्रीमन् मरुव मणन्तमख्यं वभम पुनरावृत्ति सिद्धिनां जठानं संकटानं नमोजनानं जिडानं जे अयसिता जीवसंति नागे काली संकृतवटमान समेत वंदामि। जावंती चेयमुडे अयतिरेल स्वयं तेमुडे ये संतव तत्त संतैन जावत के विसाहु भरे नपे मानते तवे सिंते सिंपानो क्रियंति दंडवीर्याणं। नमो अरत सिद्धाचार्य उपाध्याय सर्वसाधुभ्य नमो। मात्यादि पणनाण भाव विकाशी रे तेह मामति श्रुत दोय मुख्य जिन्वर भाषी रे। माती श्रुत्रीण नवी होय जग उपगार रे गुण सतरस कृत्य थी विविध प्रकार रे। क्षेप्रादि बुध भेद न करीम गुणिये रे जिन पदे श्रुत नाण तेहि जतुणिये रे। सकल क्रियानो मूल चार चार प्रमाणे रे दर्शन पिण न विधाई श्रुत न विजाणे रे। शेषना श्रुतहीन मुख कहावे रे निज विषय लयलीन नवी बतलावे रे। तीन कारण शुभ भावे श्रुत विनंदो रे निधि उदय चारी त्रिकरण वंदो रे। मत्यादि पणनाण भाव विकाशी रे तेह मामति श्रुत दोय मुख्य जिनवर भाषी रे। मस्तके अंजलि। जय वीर जगगुरु हो मम तोपभावो भैवं भवनिभ्य मकानुसारी ऐट फल सिद्धि लघु विरुद्ध चाव गुरु जन्म परत करणम च सुग्र जग तव्यन सेवना भाव मखंडा। ज्ञानपद आराधवा करेणी कौसगम वंदनवते पणवते सकारवते समानवते वहिलाभवते निरुपसगवते सदान्यायदानंद अनतुससेनं निससेनं खासेनं चेनं जमायेन मुरेण मानसेकरं बहुले पितुं साय सुमे मंगल संचालिम सुमें किं संचालिम सुमें दिति संचालिम एवं ये हिमागा रिम भोग प्रेज में कुछ जापरे तान कुंतान नमुकरण परिमि ताव कायम हानिनम मौनिनम छानिनम एक नकार का कौसक थ्रीसल के पाजो अपानमो सियामी। नमो हरिहताणं नमो रतसिताचार्यपदाय सर्वसाधुभ्यः। मत्यादिकभेदे ध्यावो नानस्वरूप स्वपदप्रकाश भासक आत्मरूप द्रव्यगुणपर्याये भेदानन्तानन्त षड्द्रव्यविभाषण मारतण्डनानन्त। नमो अरियंतानं इच्छामि खमासमनो वन्देयं जानि जाय निश्रियाय मथे मनामि। इच्छामि खमासमनो वन्देयं जानि जाय निश्रियाय मथे मनामि। इच्छामि खमासमनो वन्देयं जानि जाय निश्रियाय मथे मनामि। इच्छा कारेणा संधिसा भगवान चारित्र पद भेटवा चैत्यवंदन करू जिक्षम। चारित्र विदे सरव देश भवि जन्मन ध्यावे जस प्रसादे रंग पेन न सुर सुख पावे भर्ता दिक्वेन राज त्याग त्रिविधे मन धार्यो इन प्रसादे नाण पाए निज पद संभार्यो सहजानंद समाधि रूप गुण भूप संसारे नवनिधि चारित कल्प रूप सुख संजम धारे। जम किंचिनांतितं सग्गे पयलि मानव सिले जंजि निमिमं टाइम समय मन्नामि नमुत्थणं अरिहन्ताणं भगवन्ताणं ऐगरां तित्रां सेम संदान पुरुषत्मान पुरुषस्यान पुरुष पुण्डल्यान पुरुषवर्गतेनं लोकत्तमानं लोकज्ञानं लोकज्ञान भक्तिमान लोकप्रजग्राणं अभिज्ञानं चकुत्यानं अभिज्ञानं सरण्यानं भवितां धमद्यानं धमदेशां धमनाग्यां धमसारिणां धम्मवाचौरत चकुवटिणं अपरिहैवनानं संदानं बेटचमानं जिनानं काव्यानं तिनानं तार्यानं बुद्धानं भूयानं तानं अग्राणं सबननं सदृशं श्रीमन्मर्वमृतमखमव मपुण्डरावति सिद्धिनां जं ठाणं तं पटानं नमोचनां जीवनं जे अय्ये सिद्ध जैव सन्ति नागैकाले संपैवट्मानं सगति गेहन वन्दामि जावन्ति श्री मुढे अये तिरेले सवैं ते मुंडे ये सत्व तत् संधं जावन्त के विसा उभरे रवे महाविद्या सवि सिंते सिंपणं त्वें दण्ड विर्याणं नमो अरत सिद्धाचार्य पद्याय सर्वसाधुभ्यः। दुविध चारित सुखदाई मेरे मन में सुहाई मेरे मन में सुहाई मेरे मन में ते चारित में तद हेतु अमृत निज गुण भाष बधाई शोभन में निज गुण भाष बधाई शोभन में दुविध चरित सुखदाई मेरे मन में अनुष्ठान विषय गरल तजीने निर्मल क्रिया शुभाई पलक में निर्मल क्रिया शुभाई पलक में दुविध चरित सुखदाई मेरे मन में पापी निर्घृण पिणइन जोगे सुर नर सेव करे सुख लख में सुर नर सेव करे सुख लख में दुविध चरित सुखदाई मेरे मन में रंकादिक पिण चारित्रधारी साधी अनंत सुख पाई मुगत में साधी अनंत सुख पाई मुगत में दुविध चरित सुखदाई मेरे मन में निधि उदय कर चारित पायो गुण गण वृद्धि कराई जगत में गुण गण वृद्धि कराई जगत में दुविध चरित सुखदाई मेरे मन में दुविध चरित सुखदाई मेरे मन में सुहाई मेरे मन में सुहाई मेरे मन में। मस्तक अंजलि जय वीरा जगद्गुरु हो ममत्वपभाव भैवम निव्यमभानुसारे उपस्थिति लोक विरुद्ध च गुरुजन को प्रत्यकरणं च सुगुरुजगो सव्यन सेवनाभाव मखंडा चारित्र पद आराधवा करेणी कौसगम। वंदनवते पुणवते सकारवते समानवते गोई लाभवते निर्वसगवते सदा मे दिदाने नुपेवडमने ठामी कौसगम अनतो सस्यं निसस्यं खास्यं शरम जमायं मुद्रन मनसगणम मम लेपितुं च सुमे मंगल संचालिम सुमंगल संचालिम सुमंगल संचालिम एवं मागारे मभगव्रेज में कौसग जावरिंतान पुंतानम नमुकरणम न परिमितावकयं ठानणम वानणम झानणम एक नौकार का कौसक थी सुन के पाल जो अपानम वो सिरामी। नमो अरिहंताणं नमो अरहत सिद्धाचार्य उपाध्याय सर्वसाधुभ्य। चारित पद नमिये भजिये शमानुधान उपचार विचारे कर्म विपाके मान ये तीन विभागे प्रीति भक्ति गुण खान शुभ धर्म वचन में निसंग वचन प्रमाण। नमो अरिहंताणं इच्छामि खमासमनो वंदियं जामिजाय निशियाय मथेन नामि इच्छामि खमासमनो वंदियं जामिजाय निशियाय मथेन नामि इच्छामि खमासमनो वंदियं जामिजाय निशियाय मथेन नामि। इच्छा कारण संधीचा भगवान तप भेटवा चैत्यवंदन करूची इच्छा। सेवो तब विवार वार वसुकर्म विहंडन दुष्कर्म इच्छकसाय योग अविरति दल खंडन इच्छा रोदन शांति रूप जेव तप पर ध्यावे परमानंद पद साध्यनंद अवचल सुख पावे इन पर भावे श्री कनक केतु पद तीर्थंकर साध्य निधि उदय चारित गणी श्री पद तप पद आराध्यो। जम किंचनामृतं सगे पहिले मानसेले जाणे जन्म समय मनामि नमतो नमरेंद्र मुकुंदान विग्रंथ त्राण संयम समुदान पुरुषत्वान पुरुषस्यान पुरुष पुनर्ज्ञान पुरुष गंधतेन लोकमाम लोकनाम योग्यान लोकवान लोकचक्रान वेदांत कुंदन मगदान शरण्यानं वैदान ब्रह्मज्ञान ब्रह्मदेशं ब्रह्मनाग्यान ब्रह्मसाधनं ब्रह्मवरचुरंत चकोटेनं अपडिहय वर्णानं संधारणं वेटस्मानं जिनानं जाव्यानं तेनानं तार्यानं बुद्धानं बोह्यानं मुक्तानं मोगरानं ब्रह्मणं सौदर्शनं शिवमन्नं ब्रह्मतमुखं महा मपुनरावृत्ति सिद्धिलेनां देवतानं संपटानं नमो जिनां जीवानं जय सिद्ध जीव कुंती काले संपय वर्तमान सभ्यति विहेन वंदामि। जावंत जी मुढे अयति रियल सवैम ते मंदे संतवत संतैम जावंत के विसहु भरे रवे महाविदे सवे सिंतेजिम पणोति विहन सिद्धर्याणम नमो अरत सिद्धाचार्य पद्याय सर्वसाधुभ्य। द्वादश विध तप धारिये जिम पामे हो भव साय पार के करि कर्म करो उन मूल ने नित आपे हो रिधि मणि भंडार के मांगे बहुविध रोग ने भूताधिक हो जति धर्म विधान के ते माही आद्वादश विधे नवकाशी हो आदि जान के कनकावली रत्नावली मुक्तावली हो चंद्रायण मुख्य के निधि उदय चारित बने एति पावे हो नर सुर शिव सुख के द्वादश विध तप धारिये जिम पामे हो भव साय पार के करि कर्म तरु उन मूल ने नित आपे हो रिधि मणि भंडार के। मस्तक अंजलि जय वीरा जगगुरु हौ ममत्व भैवं भग्निव्यम गाणो डपल सिद्धि लोक विरुद्ध च गुरुजन परत कणम च सुभ गुरु जगत अग्रण सेवना गौतम खंडा तप पद आराधवा करेमी कौसगम वंदनवते पुनवते सकारवते समानवते भैलाभवते निरूपसभूते सदायन है दिधाने अनुप्रिय बुडवाने कामी कौसगम अनुतुससेम निससेम खासेम सेम जमायम उडेण मनसे कर्म लिपितुम चाय सुमी मंगल संचालन स्वयं के संचालन स्वयं के संचालन एवं ये हिमागा हिम भगवरे ये में कौसग जाप अरिहंतारं भगवंतारं नमः करणं न प्रेरिता वकयं ठानणं मनणं स्नेणं एक नौकार का कौसग थीसन के पास जो अपाणं बोसिरामि। नमो अर्यंताणं नमो रत सिद्धाचार्य उपाध्याय सर्वसाधुभ्य। तप परमालंबन बुद्धिद समता ध्यान कर्म दावानल निर्वांछक परधान जिन चरम शरीरी तप कर कर्म कपाय शिव रामा परणी चार अनंत मिलाय। नमो अर्यंताणं इच्छामि खमासमनो वंदियुं जामि जय निशियाय मते वंदामि। श्री नौपत जी चैत्यवंदन विधि करते हुए जो कोई अविधि शाक्नोमी हो वह सब मन वचन काय से मिच्छामि दुक्कडम।